नमो वेंकटेशाय। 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 वै नमवा वै नमे वै नमवा ए नमवा वै नमे नमवरुन्धे रुन्धे वै नमे नमवरुन्धे अवरुन्धे रुन्धे वावरुन्धे वीरः वीरः रुन्धे वावरुन्धे वीरः रुन्धे वीरः वीरः रुन्धे रुन्धे वीरः वै वै वीरः रुन्धे रुन्धे वीरः वै वीरः वै वै वीरः वीरः वा एष एष वै वीरः वीरः वा एषः वीरहेति वीराः वा एष एष वै वा एष देवानां देवानामेष वै वा एष देवानां एष देवानां देवानामेष एष देवानां यो यो देवानामेष एष देवानां यः देवानां यो यो देवानां देवानां योऽग्निमग्नि यो देवानां देवानां योऽग्निं योऽग्निमग्नि यो योऽग्निमुत्पादयत उत्पादयतेऽग्नि यो योऽग्निमुत्पादयते अग्निमुत्पादयत उत्पादयतेऽग्निमग्निमुत्पादयते तस्य तस्योत्पादयतेऽग्निमग्निमुत्पादयते तस्य उत्पादयते तस्य तस्योत्पादयत उत्पादयते तस्य वरुणो वरुणस्तस्योत्पादयत उत्पादयते तस्य वरुणः उत्पादयत इत्युत्पादयते तस्य वरुणो वरुणस्तस्य तस्य वरुण एवैव वरुणस्तस्य तस्य वरुण एव वरुण एवैव वरुणो वरुण एवर्णयादृणयादेव वरुणो वरुण एवर्णयात् एवर्णयादृणयादेवैवर्णयादाग्निवारुणमाग्निवारुणयादेवैवर्णयादाग्निवारुणम् अरुणयादाग्निवारुणमेकादशकपालमेकादशकपालमाग्निवारुणमेकादशकपालम् अरुणयादित्युणायात् आग्निवारुणमेकादशकपालमन्वन्वेकादशकपालमाग्निवारुणमाग्निवारुणमेकादशकपालमनो आग्निवारुणमित्याग्निवारुणम् एकादशकपालमन्वन्वेकादशकपालमेकादशकपालमेकादशकपालमेकादशकपालमनुनिः एकादशकपालमित्येकादशकपालम् अनुनिर्निरन्वनुनिर्पभेत् निर्वपेत् यय्यं वपेन् निर्निर्वपेत् यम्
वपेत्यं वपेद्वपेद्यं च जयं वपेद्वपेद्यं च यं च जयं यं चैवैव जयं यं चैव चैवैव च चैव हन्ति हन्त्येव च चैव हन्ति एव हन्ति हन्त्येवैव हन्ति यो यो हन्त्येवैव हन्ति यः हन्ति यो यो हन्ति हन्ति यश्च जयो हन्ति हन्ति यश्च यश्च जयो यश्चास्यास्य जयो यश्चास्य चास्यास्य च चास्यर्णयादृणयादस्य च चास्यर्णयात् अस्यर्णयादृणयादस्यास्यर्णयात्तौ तावृणयादस्यास्यर्णयात्तौ ऋणयात्तौ तावृणयादृणयात्तौ भागधेयेन भागधेयेन तावृणयादृणयात्तौ भागधेयेन तौ भागधिर्चिणायात् तौ भागधेयेन भागधेयेन तौ तौ भागधेयेन प्रीणादि प्रीणादि भागधेयेन तौ तौ भागधेयेन प्रीणादि भागधेयेन प्रीणादि प्रीणादि भागधेयेन भागधेयेन प्रीणादि न प्रीणादि भागधेयेन भागधेयेन प्रीणादि न भागधेयेनेति भागधेयेन प्रीणादि न प्रीणादि प्रीणादि नार्तिमार्त्यन्न प्रीणादि प्रीणादि नार्तिम् नार्तिमार्त्यन्न नार्तिमार्त्यन्न नार्तिमा आर्तिमार्तिमार्तिमार्च्छत्युर्च्छत्यार्तिमार्तिमार्च्छति आर्च्छत्युर्च्छत्यार्च्छति यजमानो यजमानार्च्छत्यार्च्छति यजमानः अर्च्छति यजमानो यजमान अर्च्छत्युर्च्छति यजमानः यजमान इति यजमानः शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्।